श्रीमद्देवी भागवतान्तर्गत मणिद्वीपवर्णनम्। ॐ श्रीमात्रे नमः। अथ श्रीमद्देवी भागवते द्वादशस्कन्धे एकादशोऽध्यायः। व्यास उवाच। पुष्परागमयादग्रे कुङ्कुमारुणविग्रहः, पद्मरागमयः सालो मध्ये भूश्चैव तादृशी। दशयोजनवान् दैर्घ्ये गोपुरद्वारसंयुतः, तन्मणिस्तम्भसंयुक्ता मण्डपाः शतशो नृप। मध्ये भुवि समासीनाश्चतुष्षष्टिमिताः कलाः, नानायुधधरा वीरा रत्नभूषणभूषिताः। प्रत्येकलोकस्तासां तु तत्तल्लोकस्य नायकाः, समन्तात् पद्मरागस्य परिवार्यस्थिताः सदा। स्वस्वलोकजनैर्जुष्टाः स्वस्ववाहनहेतिभिः, तासां नामानि वक्ष्यामि शृणुत्वं जनमेजय। पिङ्गळाक्षी विशालाक्षी समृद्धिर्वृद्धिरेव च, श्रद्धा स्वाहा स्वधाभिक्या माया संज्ञा वसुन्धरा। त्रिलोकधात्री सावित्री गायत्री त्रिदशेश्वरी, सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया। विमला चामला तद्वदरुणी पुनरारुणी, प्रकृतिर्विकृतिः सृष्टिस्थितिः संहृतिरेव च। सन्ध्या माता सती हंसी मर्दिका वज्रिका परा, देवमाता भगवती देवकी कमलासना। त्रिमुखी सप्तमुख्यन्या सुरासुरविमर्दिनी, लम्बोष्ठी चोर्ध्वकेशी च बहुशीर्षा वृकोदरी। रथरेखाह्वया पश्चात् शशिरेखा तथा परा, गगनवेगा पवनवेगा चैव ततः परम्। अग्रे भुवनपाला स्यात् तत्पश्चान्मदनातुरा, अनङ्गानङ्गमथना तथैवानङ्गमेखला। अनङ्गकुसुमा पश्चाद्विश्वरूपासुरादिका, क्षयङ्करी भवेच्चक्तिरक्षोभ्या च ततः परम्। सत्यवादिन्यथः प्रोक्ता बहुरूपा शुचिव्रता, उदाराख्या च वागीशी चतुष्षष्टिमिताः स्मृताः। ज्वलज्जिह्वाननाः सर्वा वमन्त्यो वह्निमुल्बणम्, जलं पिबामः सकलं संहरामो विभावसुम्। पवनं स्तम्भयामोऽद्य भक्षयामोऽखिलं जगत्, इति वाचं संगिरन्ते क्रोधसंरक्तलोचनाः। चापबाणधराः सर्वा युद्धायैवोत्सुकाः सदा, दंष्ट्राकटकटा रावैर्बधिरीकृतदिन्मुखाः। पिङ्गोर्ध्वकेश्यः सम्प्रोक्ताश्चापबाणकराः सदा, शताक्षौहिणिका सेनाप्येकैकस्याः प्रकीर्तिता। एकैकशक्तेः सामर्थ्यं लक्ष्यब्रह्माण्डनाशने, शताक्षौहिणिका सेना तादृशी नृपसत्तमा। किं न कुर्याज्जगत्यस्मिन् न शक्यं वक्तुमेव तत्, सर्वापि युद्धसामग्री तस्मिन् साले स्थिता मुने। रथानां गणना नास्ति हयानां करिणां तथा, शस्त्राणां गणना तद्वद्गणानां गणना तथा। पद्मरागमयादग्रे गोमेदमणिनिर्मितः, दशयोजनदैर्घ्येण प्राकारो वर्तते महान्। भास्वज्जपाप्रसूनाभो मध्यभूस्तस्य तादृशी, गोमेदकल्पितान्येव तद्वासि सदनानि च। पक्षिणस्तम्भवर्याश्च वृक्षा वाप्यः सरांसि च, गोमेदकल्पिता एव कुङ्कुमारुणविग्रहाः। तन्मध्यस्था महादेव्यो द्वात्रिं च शक्तयः स्मृताः, नानाशस्त्रप्रहरणा गोमेदमणिभूषिताः। प्रत्येकलोकवासिन्यः परिवार्य समन्ततः, गोमेदसाले सन्नद्धा पिशाचवदना नृपा। स्वर्लोकवासिभिर्नित्यं पूजिताश्चक्रबाहवः, क्रोधरक्ते क्षणाभिन्धिः पचच्छिन्धिद्दहेति च। वदन्ति सततं वाचं युद्धोत्सुकहृदन्तराः, एकैकस्या महाशक्तेर्दशाक्षौहिणिका मता।
सेना तत्राप्येकशक्तिर्लक्ष्यब्रह्माण्डनाशिनी तादृशीनां महासेना वर्णनीया कथं नृपा। रथानां नैव गणना वाहनानां तथैव च सर्वयुद्धसमारम्भस्तत्र देव्या विराजते। तासां नामानि वक्ष्यामि पापनाशकराणि च विद्याह्रीपुष्टयः प्रज्ञासिनी वाली कुहुस्तथा रुद्रा वीर्या प्रभानन्दा पोषिणी बुद्धिदा शुभा कालरात्रिर्महारात्रिर्भद्रकाली कपर्दिनी विकृतिर्दण्डिमुण्डिन्यौ सेन्दुखण्डा शिखण्डिनी निशुम्भशुम्भमथिनी महिषासुरमर्दिनी इन्द्राणी चैव रुद्राणी शङ्करार्धशरीरिणी नारी नारायणी चैव त्रिशूलिन्यपि पालिनी अम्बिकाह्लादिनी पश्चादित्येवं शक्तयः स्मृताः यद्येताः कुपिता देव्यस्तदा ब्रह्माण्डनाशनम् पराजयो न चैतासां कदाचित् क्वचिदस्ति हि गोमेदकमयादग्रे सद्वज्रमणिनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटशृङ्खलाबद्धो नववृक्षसमुज्ज्वलः सालस्तन्मध्यभूम्यादि सर्वं हीरमयं स्मृतम् गृहाणि वीथयो रथ्या महामार्गां गणानि च वृक्षालवालतरवः सारङ्गा अपि तादृशाः दीर्घिकाश्रेणयो वाप्यस्तडागाः कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैकालक्षदासीभिः सेविता मदगर्विताः तालवृन्तधराः काश्चित् चषकाढ्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योतिगर्विताः काश्चित्तच्छत्रधारिण्यश्चामराणां विधारिकाः नानावस्त्रधराः काश्चित् पुष्पकराम्बुजाः नानादर्शकराः काश्चित् कुङ्कुमलेपनम् धारयन्त्यः कज्जलं च सिन्दूरचषकं पराः काश्चिच्चित्रकनिर्मात्र्यः पादसंवाहने रताः काश्चित्तु भूषाकारिण्यो नानाभूषाधराः पराः पुष्पभूषणनिर्मात्र्यः पुष्पशृङ्गारकारिकाः नानाविलासचतुरा बह्व्य एवं विधाः पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपालेशवशात् तुच्छीकृतजगत्त्रयाः एताद्दूत्य स्मृता देव्यः शृङ्गारमदगर्विताः तासां नामानि वक्ष्यामि शृणु मे नृपसत्तमा अनङ्गरूपा प्रथमाप्यनङ्गमदना परा तृतीया तु ततः प्रोक्ता सुन्दरी मदनातुरा ततो भुवनवेगा स्यात् तथा भुवनपालिका स्यात् सर्वशिशिरानङ्गवदनानङ्गमेखला विद्युद्दामसमानाङ्ग्यः क्वनत्काञ्चीगुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशलाः सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षु तथैतासां प्राकाराद् बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः वज्रसालादग्रभागे सालो वैदूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैदूर्यभूमिः सर्वापि गृहाणि विविधानि च वीथ्यो रथ्या महामार्गाः सर्वे वैदूर्यनिर्मिताः वापीकूपतडागाश्च स्रवन्तीनां तटानि च वालुका चैव सर्वापि वैदूर्यमणिनिर्मिता तत्राष्टदिक्षु परितो ब्राह्म्यादीनां च मण्डलम् निजैर्गणैः परिवृतं भ्राजते नृपसत्तमा प्रतिब्रह्माण्डमातॄणां ताः समष्टय ईरिताः
ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणि चामुण्डाः सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्ना प्रोक्तास्तु मातरः ब्रह्मरुद्रादिदेवानां समाकारास्तु ताः स्मृताः जगत्कल्याणकारिण्यः स्वस्वसेना समावृताः तत्सालस्य चतुर्द्वार्षु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः दन्तिनः कोटिशो वाहाः कोटिशः शिबिकास्तथा हंसाः सिंहाश्च गरुडा मयूरा वृषभास्तथा तैर्युक्ताः स्यन्दनास्तद्वत् कोटिशो नृपनन्दन पार्ष्णिग्राहसमायुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च नानावादित्रयुक्तानि महाध्वजयुतानि च वैदूर्यमणिसालस्याप्यग्रे सालः परस्मृतः दशयोजनतुङ्गोऽसाविन्द्रनीलाश्मनिर्मितः तन्मध्यभूस्तथा वीथ्यो महामार्गा गृहाणि च वापीकूपतडागाश्च सर्वे तन्मणिनिर्मिताः तत्र पद्मं तु सम्प्रोक्तं बहुयोजनविस्तृतं षोडशारं दीप्यमानं सुदर्शनमिवापरम् तत्र षोडशशक्तीनां स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्ति तासां नामानि वक्ष्यामि शृणु मे नृपसत्तम कराळी विकराळी च तथोमा च सरस्वती श्रीदुर्गोषा तथा लक्ष्मी श्रुतिश्चैव स्मृतिधृतिः श्रद्धा मेधा मतिः कान्तिरार्या षोडशशक्तयः नीलजीमूतसंकाशाः करवालकराम्बुजाः समाः खेटकधारिण्यो युद्धोपक्रान्तमानसाः सेनान्यः सकला एता श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानां शक्तीनां नायिकाः स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी शक्त्युपबृंहिताः नानारथसमारूढा नानाशक्तिभिरन्विताः एतत्पराक्रमं वक्तुं सहस्रास्योऽपि न क्षमः इन्द्रनीलमहासालादग्रे तु बहुविस्तृतः मुक्ताप्राकार उदितो दशयोजनदैर्घ्यवान् मध्यभूः पूर्ववत् प्रोक्ता तन्मध्येष्टदलाम्बुजम् मुक्तामणिगणाकीर्णं विस्तृतं तु सकेसरं तत्र देवी समाकारा देव्या युधधरा सदा सम्प्रोक्ता अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इङ्गितज्ञास्तु पण्डिताः कुशलाः सर्वकार्येषु स्वामिकार्यपरायणाः देव्यभिप्रायबोध्यस्ताश्चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ताः प्रतिब्रह्माण्डवर्तिनां प्राणिनां ताः समाचारं ज्ञानशक्त्या विदन्ति च तासां नामानि वक्ष्यामि मत्तः शृणु नृपोत्तमा अनङ्गकुसुमा प्रोक्तापि अनङ्गकुसुमातुरा अनङ्गमदना तद्वदनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परं शशिरेखा च गगनरेखा चैव ततः परं पाशां कुशवराभीतिधरा अरुणविग्रहाः विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणं मुक्तासालादग्रभागे महामारकतोपरः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च षट्कोणमत्र विस्तीर्णं कोणस्था देवता शृणुः पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः कुण्डिकाक्षगुणाभीतिदण्डायुधधरः परः
तदायुधधरा देवी गायत्री परदेवता। वेदाः सर्वे मूर्तिमन्तः शास्त्राणि विविधानि च। स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्ति हि। ये ब्रह्मविग्रहाः सन्ति गायत्री विग्रहाश्च ये। व्याहृतीनां विग्रहाश्च ते नित्यं तत्र सन्ति हि। रक्षः कोणे शङ्खचक्रगदाम्बुजकराम्बुजा। सावित्री वर्तते तत्र महाविष्णुश्च तादृशः। ये विष्णुविग्रहाः सन्ति मत्स्यकूर्मादयोऽखिलाः। सावित्री विग्रहा ये च ते सर्वे तत्र सन्ति हि। वायुकोणे परश्वक्षमालाभयवरान्वितः। महारुद्रो वर्ततेऽत्र सरस्वत्यपि तादृशी। ये ये तु रुद्रभेदाः स्युर्दक्षिणास्यादयो नृपा। गौरीभेदाश्च ये सर्वे ते तत्र निवसन्ति हि। चतुष्षष्ट्यागमा ये च ये चान्येऽप्यागमाः स्मृताः। ते सर्वे मूर्तिमन्तश्च तत्रैव निवसन्ति हि। अग्निकोणे रत्नकुम्भं तथा मणिकरण्डकम्। दधानो निजहस्ताभ्यां कुबेरो धनदायकः। नानावीथीसमायुक्तो महालक्ष्मीसमन्वितः। देव्या निधिपतिस्त्वास्ते स्वगुणैः परिवेष्टितः। वारुणे तु महाकोणे मदनो रतिसंयुतः। पाशाङ्कुशधनुर्बाणधरो नित्यं विराजते। शृङ्गारामूर्तिमन्तस्तु तत्र सन्निहिताः सदा। ईशानकोणे विघ्नेशो नित्यं पुष्टिसमन्वितः। पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते। विभूतयो गणेशस्य यायाः सन्ति नृपोत्तमा। ताः सर्वाणि वसन्त्यत्र महैश्वर्यसमन्विताः। प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समष्टयः। ये ते ब्रह्मादयः प्रोक्ताः सेवन्ते जगदीश्वरीम्। महामारकतस्याग्रे शतयोजनदैर्घ्यवान्। प्रवालसालोऽस्त्यपरः कुङ्कुमारुणविग्रहः। मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत्। तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च। हृल्लेखा गगना रक्ता चतुर्थी तु कराळिका। महोच्छुष्मा पञ्चमी च पञ्चभूतसमप्रभाः। पाशाङ्कुशवराभीतिधारिण्योमितभूषणाः। देवी समानवेशाढ्या नवयौवनगर्विताः। प्रवालसालादग्रे तु नवरत्नविनिर्मितः। बहुयोजनविस्तीर्णो महासालोऽस्ति भूमिपा। तत्र चाम्नाय देवीनां सदनानि बहून्यपि। नवरत्नमयान्येव तडागाश्च सरांसि च। श्रीदेव्या एव ताराः स्युस्ते तत्र निवसन्ति हि। महाविद्या महाभेदाः सन्ति तत्रैव भूमिपा। निजावरणदेवीभिर्निजभूषणवाहनैः। सर्वदेव्यो विराजन्ते कोटिसूर्यसमप्रभाः। सप्तकोटिमहामन्त्रदेवताः सन्ति तत्र हि। नवरत्नमयादग्रे चिन्तामणिगृहं महत्। तत्रत्यं वस्तुमात्रं तु चिन्तामणिविनिर्मितम्। सूर्योद्गारोपलैस्तद्वच्चन्द्रोद्गारोपलैस्तथा। विद्युत्प्रभोपलैस्तम्भाः कल्पितास्तु सहस्रशः। येषां प्रभाभिरन्तस्थं वस्तु किञ्चिन्न दृश्यते। इति श्रीमद्देवी भागवते महापुराणे 12 स्कन्धे पद्मरागादिमणिविनिर्मितप्राकारवर्णनं नाम 11 अध्यायः।